इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सुरेशचन्द्र शर्मा। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी गतदिने मध्यप्रदेशस्य उज्जैन नगरे महाकाल लोक परियोजनायाः प्रथमं चरणं राष्ट्राय समर्पितवान्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य प्रभृति त्रिपुरा असम राज्ययोः त्रिदिवसीय यात्रारता भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी दृश्य श्रव्य परक सन्देश माध्यमेन संयुक्त राष्ट्र भूस्थानिक अन्ताराष्ट्रिय समवायं सम्बोधितवान्। अपि च क्रीडा वार्तासु भारत दक्षिण अफ्रीकयोः मध्ये समायोजिते तृतीय निर्णायके च द्वन्द्वे भारतेन दक्षिण अफ्रीका दलं सप्त क्रीडक पुरस्सरं पराभूय त्रिस्पर्धात्मिका एकदिवसीय स्पर्धा मालिका विजिता। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य राष्ट्रं ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकृत्य सुरक्षिताः भवन्तु। मुखावरकं सन्धारयन्तु। सामाजिकदूरतां परिपालयन्तु। पाणिपादं च यथासमयं प्रक्षालयन्तु। औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी गतदिने मध्यप्रदेशस्य उज्जैन नगरे महाकाल लोक परियोजनायाः प्रथमं चरणं राष्ट्राय समर्पितवान्। श्रीमोदी महाकाल मन्दिरे पूजार्चनमपि कृतवान्। उद्घाटन समारोह पुरस्सरं एकां जनसभां सम्बोधयन् प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् भारते धर्मणः अर्थः कर्तव्याणां सामूहिकं निर्धारणम्। इतोऽपि अस्माकं धर्मणः लक्ष्यं वर्तते विश्वकल्याणं जनजीवन सेवा च। श्रीमोदी संस्कृत्याः महत्वं प्रतिपादयन् समुदीरितवान् यत् सफलतायाः शिखरं दिशि आवश्यकं वर्तते यत् राष्ट्रं स्वीय सांस्कृतिक विषयिकीम् उच्चतमां स्थितिं प्राप्नोत्, स्वाभिज्ञान पुरस्सरं अग्रे संवर्धयेत् च। प्रधानमन्त्री सांस्कृतिक प्रतिपत्तेः महत्वं वर्णयन् उक्तवान् यत् एतादृशस्य विशाल राष्ट्रस्य सांस्कृतिक वैभवं तदा सुस्थापितं भविष्यति यदा अस्य विजय पताका समग्रेपि विश्वपटले सुस्थापिता भवेत्। मध्यप्रदेशस्य राज्यपालः मंगूभाई पटेलः, मुख्यमंत्री शिवराज सिंह चौहानः, केन्द्रीयः मंत्री नरेन्द्र सिंह तोमरः, डॉ वीरेन्द्र कुमारः, ज्योतिरादित्य सिंधिया च समारोहे समुपस्थिताः आसन्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य प्रभृति त्रिपुरा असम राज्ययोः त्रिदिवसीय यात्रारता भविष्यति। राष्ट्रपतिः अद्य स्वीय यात्रावधौ त्रिपुरा राज्य न्यायिक अकादम्याः उद्घाटनं विधास्यति। अथ त्रिपुरा राष्ट्रिय विधि विश्वविद्यालयाय आधारशिलामपि अद्य स्थापयिष्यति। राष्ट्रपतिः आभासीय माध्यमेन अगरतला राजधानी परिसरे एमएलए इत्येतत् छात्रावासस्य उद्घाटनमपि विधास्यति। अथ त्रिपुरा शासन सम्बद्धानां नैकासां परियोजनानां यथा मार्ग विद्यालय छात्रावासादीनामपि आधारशिलां स्थापयिष्यति। अगरतलायां त्रिपुरा शासने तत्सम्माने समायोक्ष्यमाणे स्वागत समारोहे अपि श्रीमती मुर्मुः भागं भजिष्यति। श्वः राष्ट्रपतिः असम शासनस्य विभिन्नानां परियोजनानां उद्घाटनम् आधारशिलां च स्थापयिष्यति। प्रधानमन्त्री नरेन्द्र मोदी दृश्य श्रव्य परक सन्देश माध्यमेन संयुक्त राष्ट्र भूस्थानिक अन्ताराष्ट्रिय समवायं सम्बोधितवान्। एतत् समारोहं सम्बोधयन् श्रीमोदी आपत्काले पारस्परिक सहयोगाय वैश्विक संकुल मध्ये सांस्थानिक उपागमानां महत्वं प्रकटितवान्। समारोहस्य मुख्यः विषयः वैश्विक ग्रामस्य भूसशक्तीकरणम् अथ न कोऽपि जनः वञ्चितः इति। अन्ते च क्रीडावार्तासु भारत दक्षिण अफ्रीकयोः मध्ये अनुवर्तमानायां त्रिस्पर्धात्मिकायाम् एकदिवसीय क्रिकेट क्रीडा श्रृंखलायां भारतेन विजयं प्राप्तम्। गतदिने देहलीस्थे अरुण जेटली क्रीडांगणे समायोजिते तृतीय निर्णायके भारतेन विजयः सम्प्राप्तः। इति वार्ताः।